ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇವತ್ತು ಶ್ರೀ ನೃಸಿಂಹದೇವರು ಭೂಮಿಯಲ್ಲಿ ಅವತರಿಸಿದ ದಿನ ಅಂದರೆ ಇವತ್ತು ನೃಸಿಂಹ ಜಯಂತಿ ಈ ನೃಸಿಂಹ ಜಯಂತಿಯ ಅಂದರೆ ಇವತ್ತು ಸಿದ್ಧಿಯೋಗ ಬಂದಿದೆ ಈ ವಿಶೇಷ ದಿನ ನಾವು ಶ್ರೀ ಶಂಕರ ಅಂದರೆ ಶಿವದೇವರೇ ಹೇಳಿದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ನೃಸಿಂಹ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವು ಮಂತ್ರರಾಜ ಮತ್ತು ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಶಂಕರಕೃತ ಶ್ರೀ ನೃಸಿಂಹ ಮಂತ್ರರಾಜಪದ ಮಂತ್ರ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಮಹಾಸಂಕಟದಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಆಪತ್ತುಗಳು ನಾಶವಾಗುತ್ತವೆ ದುಷ್ಟಶಕ್ತಿ ಪ್ರಭಾವ ನಾಶವಾಗುತ್ತದೆ ದುಃಖ ಹಾಗೂ ಕಷ್ಟಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ಮತ್ತು ಮನಸ್ಸಿಗೆ ಶಾಂತಿ ಸಿಗುತ್ತದೆ ಹಾಗಾಗಿ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿ ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರವಣ ಮಾಡಿ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಬಾಣಂತಿಯರು ಹುರುಳಿ ಸಾರನ್ನು ನಿರಂತರವಾಗಿ ಸೇವಿಸಬೇಕು ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಗರ್ಭಾಶಯದ ನೋವು ಕಡಿಮೆಯಾಗುತ್ತದೆ ಮತ್ತು ಗರ್ಭಾಶಯದ ಸೋಂಕು ಬರದಂತೆ ಕಾಪಾಡುತ್ತದೆ ಇಷ್ಟೇ ಅಲ್ಲದೆ ಮಗುವಿಗೂ ಉತ್ತಮ ಪೌಷ್ಟಿಕಾಂಶ ದೊರೆಯುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಜಯ ಶ್ರೀ ನರಸಿಂಹಾಯೆಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ನರವತ್ಸಿಂಹವಚ್ಚೈವಾ ಯಸ್ಯ ರೂಪಂ ಮಹಾತ್ಮನಃ ಮಹಾಶಟಂ ಮಹಾದಂಶ್ರಂ ತಂ ಶ್ರೀಸಿಂಹಂ ನಮಾಮ್ಯಹಂ नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्टम् तम्रसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रम् तमृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तम्रसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्टम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंश्रं तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तम्रिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंश्रं तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तम्रसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्टम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्टम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्टम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रं तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्टम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्ट्रं तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तम्रिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तम्रिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्ट्रम् तम्रिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंश्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंश्रं तं नृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्ट्रम् तमृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंश्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंश्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंश्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्टम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्टम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् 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 तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तम्रिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्ट्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तम्रिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तम्रसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंश्रम् तमृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्टं तमृसिंहं नमाम्यहम् नरवसिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्टं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रं तं नृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटं महादंष्ट्रं तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तमृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्ट्रं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तमृसिंहम् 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 नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्टम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंष्ट्रम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंष्ट्रम् तम्रिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठम् महादंष्ट्रम् तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासठं महादंष्टं तं नृसिंहं नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंश्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठं महादंश्रं तम्रसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासटम् महादंश्रम् तमृसिंहम् नमाम्यहम् नरवत्सिंहवच्चैव यस्य रूपम् महात्मनः महासठम् महादंश्रम् तमृसिंहम् नमाम्यहम्